प्रणम्य शिरसादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिंगाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं बालचंद्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्धान्य पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकर प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रां मोक्षार्थी लभते गति जपे गणपति स्तोत्रं षड्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिंच लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पये अस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशनं गणपति स्तोत्रं संपूर्णम्।